नमस्कारः। ईपीजी पाठशालायामस्यां भवतां सर्वेषां स्वागतम्। अहमस्मि डॉक्टर देशबन्धुः। आग्रानगरस्थ डॉक्टर भीमराव अम्बेडकर विश्वविद्यालयस्य संस्कृतविभागे सहायकाचार्यरूपेण कार्यं करोमि। अद्य ज्योतिषशास्त्रान्तर्गतं होरास्कन्धान्तर्गतं ग्रहदृष्टि विषयमधिकृत्य व्याख्यानं करोमि। पाठ्यांशे अस्मिन् ग्रहाणां सामान्यदृष्टिः, ग्रहाणां विशिष्टादृष्टिः, जातकशास्त्रे ग्रहाणां दृष्टिः, ताजिकशास्त्रे च ग्रहाणां दृष्टिः, जैमिनीमतानुसारं राशीनां दृष्टिः, ग्रहाणां शत्रुदृष्टिः, ग्रहाणां मित्रदृष्टिः च निरूपिता। प्रथमं तावत् यत् पिण्डे तत् ब्रह्माण्डे सिद्धान्तेन अनेन जीवात्मब्रह्माण्डयोः साम्यं प्रतिपादितम्। संसारस्य प्रत्येकं पदार्थे पञ्चमहाभूताः राजन्ते। मनुष्यशरीरः यथा पञ्चमहाभूतात्मकः तथैव सृष्टिरियमपि पञ्चमहाभूतात्मिका। ब्रह्माण्डस्य सर्वेऽपि पदार्थाः पञ्चमहाभूतात्मकाः एव। सूर्यादयः ग्रहाः अपि पञ्चमहाभूतात्मकाः। अतः ग्रहमनुष्ययोः साम्यं वर्तते। तत्साम्यं विविधेषु ग्रन्थेषु अपि प्रतिपादितं। मनुष्यवत् ग्रहेष्वपि केचन राजानः, केचन सचिवाः, केचन भृत्यादयः भवन्ति। सूर्यादीनां ग्रहाणामपि पारस्परिकी मित्रता शत्रुता वा भवति। ज्योतिषशास्त्रस्य विविधेषु ग्रन्थेषु ग्रहाणाम् आत्ममनस्तत्वमपि प्रतिपादितं। मानवीय शरीरमनु सूर्यादीनां ग्रहाणां दृष्टिरपि प्रतिपादिता। जातकशास्त्रे निरूपिता ग्रहाणां दृष्टिः। लोके यथा मनुष्याः मैत्री, शत्रुता, उदासीनादि प्रवृत्त्यानुसारं पश्यन्ति तथैव ग्रहाणामपि दृष्टिः कल्पिताः। सूर्यादयः ग्रहाः परस्परं पूर्वोक्तभावनया पश्यन्ति। ग्रहाणां पारस्परिकी दृष्टिः तेषां ग्रहाणां शुभाशुभत्वयोः हेतुः। ग्रहाणां पारस्परिकः चतुर्विधः सम्बन्धः भवति। तेषु एकः दृष्टिसम्बन्धोऽपि वर्तते। कोऽपि ग्रहः यस्मिन् भावे भवति तस्य भावस्य शुभाशुभं फलं तु ददाति एव। यं यं भावं पश्यति तस्यापि शुभाशुभफलं ददाति। पाराशरमतम् अनुसारं तु यावत् द्वयोः ग्रहयोः चतुर्विधेषु सम्बन्धेषु एकोऽपि सम्बन्धो न भवति तावत् तौ शुभफलं दातुं न शक्नुतः। ज्योतिषशास्त्रस्य प्रायशः सर्वे आचार्याः ग्रहाणां दृष्टिम् अङ्गीकुर्वन्ति। केवलं जैमिनीमतमिदं यत् ग्रहाणां स्वकीया दृष्टिः न भवति अपितु राशीनां दृष्टिः भवति। ग्रहाः अपि राश्यानुसारं पश्यन्ति। ग्रहाणां स्वकीया स्वतन्त्रा दृष्टिः न भवति। जैमिनीसूत्रे राशीनां दृष्टिः प्रतिपादिता। राशीनां दृष्टिः तालिकामाध्यमेन एवं निरूपिता। जैमिनीमतमिदं सर्वमान्यं न वर्तते। जातकशास्त्रे ग्रहाणां दृष्टिः एव सर्वमान्या वर्तते। ग्रहाणां दृष्टिरपि द्विविधा। सामान्यदृष्टिः, विशिष्टादृष्टिः। सामान्यदृष्टिः सर्वे ग्रहाः स्वस्थानात् दशमं, तृतीयं च, नवमं, पंचमं च, चतुर्थम अष्टमं च, सप्तमं च स्थानं क्रमशः
एकपादात्मिकया द्विपादात्मिकया त्रिपादात्मिकया पूर्णदृष्ट्या च पश्यन्ति। ग्रह पाददृष्ट्यानुसारमेव शुभाशुभफलं प्रयच्छन्ति। तद्यथा दशम तृतीये नवपञ्चमे चतुर्थाष्टमे कलत्रं च पश्यन्ति पादवृद्ध्या फलानि चैवं प्रयच्छन्ति। लोकेऽपि दृश्यते यत् यदा मनुष्यः कञ्चिदपि पदार्थम् एकपादात्मिकया दृष्ट्या पश्यति तदा पदार्थः स्पष्टरूपेण न दृश्यते। यतो हि मनुष्यस्य अवधानमपि एकपादमितमेव भवति। अतः दर्शनस्य फलमपि एकपादमितमेव भवति। यं पदार्थं मनुष्यः द्विपादात्मिकया दृष्ट्या पश्यति मनुष्यस्य तत्पदार्थविषयकम् अवधानमपि पादार्थमितमेव भवति। एवमेव यं पदार्थं कोऽपि जनः पादहीनदृष्ट्या पश्यति तत्र तस्य अवधानमपि पादोनं भवति। यत्र जनः सम्पूर्णदृष्ट्या सम्यक् रूपेण पश्यति तत्र तस्य अवधानमपि सम्पूर्णं भवति। सम्पूर्णेन अवधानेन सह सम्पादितस्य कार्यस्य फलमपि सम्पूर्णं भवति। एवमेव सर्वेषां ग्रहाणामपि एकपादात्मिका पादार्धात्मिका पादोनात्मिका सम्पूर्णा च दृष्टिः वर्तते। ग्रह यस्मिन् राशौ स्थितस्तस्माद् तृतीयराशौ दशमराशौ वा ये ग्रहा तान् प्राकृतो ग्रह एकपादात्मिकया दृष्ट्या पश्यति। पंचमराशौ नवमराशौ वा ये ग्रहा तान् प्राकृतग्रह पादार्धात्मिकया दृष्ट्या पश्यति। चतुर्थराशौ अष्टमराशौ वा ये ग्रह तान् प्राकृतग्रह पादोनात्मिकया दृष्ट्या पश्यति। सप्तमराशौ ये ग्रहाः स्थिताः तान् पूर्णतया पश्यति। यदि तेषु भावेषु कोऽपि ग्रहः नास्ति तदा तं भावमेव ग्रहाः पाददृष्ट्या पश्यन्ति। पाददृष्ट्यानुसारमेव ग्रहाणां फले शुभाशुभत्वं ज्ञायते। ग्रहाणां पादात्मिकायाः दृष्टे हेतुवर्ण्यते यत् सप्तमो भावः जायाभावः। सर्वेषां जीवानां सर्वाधिकम् अवदानं स्वपत्न्यां भवति। अतः सर्वेषां ग्रहाणामपि सर्वाधिकम् अवदानं जायाभावे भवति। सर्वे ग्रहाः सप्तमं भावं पूर्णतया पश्यन्ति। तदनन्तरं मनुष्यः सुखस्य विषये आयुर्विषये च सर्वाधिकः चिन्तितो भवति। चतुर्थो भावः सुखभावः, अष्टमश्च आयुर्भावः। अतः सर्वे ग्रहाः चतुर्थम् अष्टमं च भावं त्रिपादात्मिकया दृष्ट्या पश्यन्ति। तदनन्तरं मनुष्यस्य कृते विद्यायाः धर्मस्य च सर्वाधिका आवश्यकता भवति। पुरुषार्थचतुष्टयेष्वपि धर्मस्य गणना कृता। धर्मसम्पादनाय ज्ञानम् आवश्यकं। पंचमो विद्याभावः, नवमो धर्मभावश्च। अतः सर्वे ग्रहाः पंचमं नवमं च भावं पादार्धात्मिकया दृष्ट्या पश्यन्ति। सर्वेषां सुखानां प्राप्तये पराक्रमस्य कर्माणां च आवश्यकता भवति। यद्यपि मनुष्यस्य पराक्रमे कर्मसु च न्यूनमेव अवधानं भवति, पराक्रमभावः तृतीयः, कर्मभावश्च दशमः। अतः सर्वे ग्रहाः तृतीयं भावं दशमं च भावं पादात्मिकया दृष्ट्या पश्यन्ति। ग्रहाणां सामान्यदृष्टिरियं व्याख्याता। सामान्यदृष्टिरियं जन्माङ्गेऽस्मिन् एवं ज्ञायते। उदाहरणार्थं कुण्डल्यामस्यां
चंद्रः मेषराशो नवमे भावे च वर्तते। मेषात् तृतीये स्थाने दशमे स्थाने च कोऽपि ग्रहः नास्ति। नवमभावात् तृतीयं स्थानम् एकादशो भावः, दशमं स्थानं च षष्ठो भावः। एतयोः द्वयोः भावयोः चन्द्रस्य पादात्मिका दृष्टि वर्तते। सर्वे ग्रहाः स्वस्थानात् नवमं पंचमं च भावं पादार्धात्मिक्या दृष्ट्या पश्यन्ति। नवमभावस्थ सोमात् पंचमं स्थानं प्रथमो भावः, नवमं स्थानं च पंचमो भावः। पंचमे भावे रविबुधगुरवश्च चन्द्राः एतान् सर्वान् पादार्धात्मिक्या दृष्ट्या पश्यति। प्रथमे भावेपि चन्द्रस्य पादार्धात्मिका दृष्टि वर्तते। सर्वे ग्रहाः स्वस्थानात् चतुर्थम् अष्टमं च स्थानं पादौनात्मिक्या दृष्ट्या पश्यन्ति। सोमात् चतुर्थं द्वादशो भावः, अष्टमं च चतुर्थो भावः। द्वादशे भावे कोऽपि ग्रहः नास्ति। चतुर्थे भावे च शुक्रः स्थितः। चन्द्रस्य द्वयोः स्थानयोः पादोनात्मिका दृष्टिः वर्तते। सर्वे ग्रहाः स्वस्थानात् सप्तमं स्थानं पूर्णतया पश्यन्ति। सोमात् सप्तमं स्थानं तृतीयो भावः। तृतीये भावे शनि भौमो अवस्थितो। चन्द्रस्य द्वयोः पूर्णा दृष्टिः वर्तते। इदानीं कुण्डल्यामस्यां शनि भौमयोः दृष्टि विचार्यते। शनि भौमो कुण्डल्यामस्यां तृतीये भावे तुला राशि स्थितो। द्वयोः नवमे भावे सप्तमी दृष्टि वर्तते। शनेः षष्ठे भावे दशमे च भावे पादोनात्मिका दृष्टि वर्तते। द्वयोः सप्तमे भावे एकादशे च भावे पादार्धात्मिका दृष्टि तथा च पंचमे भावे द्वादशे भावे च भौमस्य पादात्मिका दृष्टि वर्तते। इदानीं कुण्डल्यामस्यां शुक्रस्य दृष्टि विचार्यते। शुक्रः कुण्डल्यामस्यां चतुर्थे भावे वृश्चिक राशिस्थः। शुक्रः दशमं भावं पूर्णतया पश्यति। शुक्रः सप्तमं भावम् एकादशं भावं च पादोनात्मिक्या दृष्ट्या पश्यति। शुक्रः अष्टमं द्वादशं च भावं पादार्धात्मिक्या दृष्ट्या पश्यति। तथा च षष्ठं भावं प्रथमं भावं च पादात्मिक्या दृष्ट्या पश्यति। इदानीं कुण्डल्यामस्यां सूर्यबुधगुरूणां दृष्टि विचार्यते। सूर्यबुधगुरवः कुण्डल्यामस्यां पंचमे भावे धनुराशिस्थः। तस्मात् भावात् सूर्यबुधगुरवः एकादशं भावं पूर्णतया अवलोकयन्ति। इमे ग्रहाः अष्टमं द्वादशं च भावं त्रिपादात्मिक्या दृष्ट्या पश्यन्ति। सूर्यबुधयोः नवमे प्रथमे च भावे पादार्धात्मिका दृष्टि वर्तते। जीवस्य पादार्धात्मिका दृष्टि न भवति। तथा च सूर्यबुधजीवानां सप्तमे द्वितीये च भावे पादात्मिका दृष्टि वर्तते। एवं सर्वेषां ग्रहाणां सोदाहरणं सामान्या दृष्टि प्रतिपादिता। चक्रेण अनेन ग्रहाणां पाददृष्टि ज्ञायते। तद्यथा यदि कोऽपि ग्रहः कमपि भावं पश्यति तदा तस्य ग्रहस्य दृष्टिः भावस्थे ग्रहे अपि ज्ञातव्या। भावस्थे राशावपि ज्ञातव्या। केषाञ्चन ग्रहाणां वशिष्ठा दृष्टिरपि व्याख्याता। स च ग्रहाणां वशिष्ठा दृष्टिः। शनिः स्वस्थानात्
तृतीयं दशमं च स्थानं पूर्णतया अवलोकयति। गुरुः स्वस्थानात् नवमं पंचमं च स्थानं पूर्णतया अवलोकयति। भौमः स्वस्थानात् चतुर्थम् अष्टमं च स्थानं पूर्णतया अवलोकयति। अवशिष्टाः सूर्यचन्द्रबुधशुक्राः स्वस्थानात् सप्तमं स्थानं पूर्णतया अवलोकयन्ति। तद्यथा पूर्णं पश्यति रविजस्तृतीयदशमे त्रिकोणमपि जीवाः चतुरस्रं भूमिसुताः सितार्कबुधहिमकराः कलत्रं च। शनिः तृतीयं दशमं च स्थानं पूर्णतया अवलोकयति। यतो हि शनिः ग्रहाणां भृत्या पराक्रमशीलाः भृत्या एव राज्यस्य सम्यक् रक्षणं करोति। तृतीयः भावस्तु पराक्रमभावः, दशमस्तु राज्यभावः। भृत्यस्य पूर्णा दृष्टिः पराक्रमे राज्ये च आवश्यकी। अनेनैव राज्यस्य उन्नतिर्भवति। अतः शनि तृतीयं दशमं च स्थानं पूर्णतया पश्यति। बृहस्पति नवमं पंचमं च स्थानं पूर्णतया अवलोकयति। बृहस्पति ग्रहाणां सचिवः आचार्यश्च स एव विद्यायाः स्वामी। पंचमो भावः विद्याभावः, नवमभावस्तु धर्मभावः। कस्यापि मनुष्यस्य समाजस्य राष्ट्रस्य वा संवर्धनाय विद्याधर्मयोः महत्त्वं सर्वाधिकं भवति। अतः विद्यास्थानेषु धर्मस्थानेषु च सचिवस्य पूर्णा दृष्टि अत्यावश्यकी। आचार्यः यदि विद्यास्थानं धर्मस्थानं च पूर्णतया पश्यति तदेव कस्यापि मनुष्यस्य समाजस्य राष्ट्रस्य वा उन्नयनं सम्यक् दिशि भवितुं शक्यते। अतः बृहस्पति पंचमं नवमं च भावं पूर्णतया अवलोकयति। भौमः चतुर्थम् अष्टमं च भावं पूर्णतया पश्यति। भौमः ग्रहाणां सेनापतिः, चतुर्थः सुखभावः, अष्टमस्तु आयुर्भावः। चतुर्थस्थानात् सुखम्, अष्टमस्थानाच्च आयुः चिन्त्यते। कस्यापि राष्ट्रस्य मनुष्याणां सुखस्य रक्षणम् आयुषा रक्षणं च सेनापति एव करोति। अतः भौमः चतुर्थम् अष्टमं च स्थानं पूर्णतया पश्यति। एवं प्रकारेण शनि भौम जीवेभ्यः विशिष्टा दृष्टिः प्रदत्ता। ग्रहाणां विशिष्टा दृष्टिः जन्माङ्गमाध्यमेन ज्ञायते। कुण्डल्यामस्यां शनिः तृतीयभावस्थः। शनिः स्वस्थानात् तृतीयं सप्तमं दशमं स्थानं च पूर्णतया पश्यति। अतः कुण्डल्यामस्यां शनिः पंचमं नवमं द्वादशं च भावं पूर्णतया अवलोकयति। भौमोऽपि कुण्डल्यामस्यां तुलाराशौ तृतीयभावस्थः। भौमा स्वस्थानात् चतुर्थं सप्तमं अष्टमं च स्थानं पूर्णतया पश्यति। अतः कुण्डल्यामस्यां भौमः षष्ठं नवमं दशमं च स्थानं पूर्णतया पश्यति। बृहस्पति कुण्डल्यामस्यां धनुराशौ पंचमभावस्थिता। बृहस्पति स्वस्थानात् पंचमं सप्तमं नवमं च स्थानं पूर्णतया पश्यति। अतः कुण्डल्यामस्यां बृहस्पति नवमं एकादशं प्रथमं च भावं पूर्णतया पश्यति। ग्रहाणां विशिष्टा पूर्णा दृष्टि चक्रेणेनापि ज्ञायते। यं स्थानं ग्रह पादात्मिक्या दृष्ट्या पश्यन्ति तस्या भावस्य फलमपि पादमितमेव प्राप्यते।
यस्मिन् स्थाने ग्रहाणां पूर्णा दृष्टि भवति तस्या भावस्यापि ते ग्रहा पूर्णं फलं प्रयच्छन्ति। राहु केतवोः दृष्टिविचाराः। आचार्यवराहमिहिरेण सप्त एव ग्रहा अंगीकृताः। तन्मते राहु केतु ग्रहो न स्तः। अतः आचार्येण मित्रामित्रकथने दृष्टिविचारे च राहु केतवो विचाराः न कृताः। केचन आचार्याः राहु केतवोः दृष्टिमंगीकुर्वन्ति। पाराशरेणपि राहु केतवोः दृष्टिः अंगीकृता। तन्मते राहु स्वस्थानात् पंचमं सप्तमं नवमं द्वादशं स्थानं च पूर्णतया पश्यति। द्वितीयं स्थानं दशमं स्थानं च पादार्धदृष्ट्या पश्यति। तृतीयं स्थानं षष्ठं स्थानं च पादात्मिक्या दृष्ट्या पश्यति। राहु स्वभवनं न पश्यति। अतः राहो त्रिपादात्मिका दृष्टिः न भवति। तद्यथा सुतमदन नवान्ते पूर्णं दृष्टिं तमस्या युगलदशम गेहेश्चार्धदृष्टिं वदन्ति। सहज रिपु विपक्षान् पाददृष्टिमुनिन्द्रा निज भवनमुपेतो लोचनान्दाः प्रदिष्टाः। केचन आचार्याः केतोः दृष्टिरपि इयमेव अंगीकुर्वन्ति। केषाञ्चन आचार्याणां मतमिदं यत् केतोः दृष्टिः न भवति यतो हि केतोः शिरः नास्ति। राहो दृष्टिः जन्माङ्गमाध्यमेनपि प्रतिपादिता। तद्यथा कुण्डल्यामस्याम राहु दशमे भावे वृषराशिस्था। राहु स्वस्थानात् पंचमं सप्तमं नवमं द्वादशं च भावं पूर्णतया पश्यति। अतः राहु द्वितीयं चतुर्थं षष्ठं नवमं च भावं पूर्णतया पश्यति। राहु स्वस्थानात् द्वितीयं दशमं च स्थानं पादार्धात्मिक्या दृष्ट्या पश्यति। अतः एकादशे सप्तमे च भावे राहु पादार्धात्मिका दृष्टिः वर्तते। राहु स्वस्थानात् तृतीयं षष्ठं च स्थानं पादात्मिक्या दृष्ट्या पश्यति। अतः द्वादशे तृतीये च भावे राहो पादात्मिकाः दृष्टिः वर्तते। केतोः दृष्टिरपि इयमेव ज्ञातव्या। ग्रहाणां दृष्टिरियं केवलं जातकशास्त्रे विचारणीया वर्तते। ताजिकशास्त्रे तु ग्रहाणां दृष्टि भिन्नरीत्या निरूप्यते। ताजिकशास्त्रस्य विविधेषु ग्रन्थेषु ग्रहाणां दृष्टि एवं निरूपिता। वर्षकुण्डल्यां ग्रहाणां दृष्टि द्विविधा भवति। मित्रदृष्टि शत्रुदृष्टि च। दृष्टिरियम् अग्रे चतुः प्रकारिका भवति। तद्यथा प्रत्यक्षस्नेहा गुप्तस्नेहा गुप्तवैरा प्रत्यक्षवैरा। मित्रदृष्टि वर्षकुण्डल्यां सर्वे ग्रहा स्वस्थानात् पंचमं नवमं च स्थानं पश्यन्ति। दृष्टिरियं बलवती प्रत्यक्षस्नेहा च कथ्यते। दृष्टिरियं चतुर्थंशन्यूना अर्थात पादोनात्मिका पंचचत्वारिंशत्कलात्मिका च कथ्यते। ग्रहाणां दृष्टिरियं यस्मिन् भावे भवति तत् भावसम्बन्धी सर्वं शुभफलं प्राप्यते। अतः अस्याः नाम मेलापिका दृष्टिरपि वर्तते। वर्षकुण्डल्यां सर्वे ग्रहा स्वस्थानात् तृतीयं एकादशं च स्थानं गुप्तस्नेह दृष्ट्या पश्यन्ति। दृष्टिरियं त्रयंशोना चत्वारिंशत्कलात्मिका च कथिता। एकादशे स्थाने च या दृष्टि सा षडंशवती दशकलात्मिका च कथिता। दृष्टिरियमपि कार्यस्य
संसिद्धिदा भवति तद्यथा दृष्टि स्यान्नवपञ्चमे बलवती प्रत्यक्षाः प्रत्यक्षताः स्नेहदा पादो नाखिलकार्यसाधनकरी मेलापकाख्योच्यते गुप्तस्नेहकरी तृतीयभवने कार्यस्य संसिद्धिदा त्रिंशो नाकथिता तृतीयभवने षड्भागदृष्टिर्भवे शत्रुदृष्टिः वर्षकुण्डल्यां सर्वे ग्रहा स्वस्थानात् चतुर्थं स्थानं दशमं च स्थानं गुप्तशत्रुदृष्ट्या पश्यन्ति। दृष्टिरियं पादमिता अर्थात चतुर्थांशमिता पंचदशकलात्मिका च भवति। दृष्टिरियं हानिप्रदा मन्यते। दृष्टिरियं कार्यस्य अभीष्टस्य विध्वंसकारिणी कथिता। वर्षकुण्डल्यां सर्वे ग्रहा स्वस्थानात् सप्तमं स्थानं प्रथमं च स्थानं प्रत्यक्षशत्रुदृष्ट्या पश्यन्ति। दृष्टिरियं पापफलं ददाति। युद्धकारिणी क्लेशकारिणी च दृष्टिरियं कथ्यते। दृष्टेः फलं तदेव प्राप्यते यदा द्रष्टुर्दृश्ययोर्मध्ये अन्तरं द्वादशांशादधिकं न भवति तद्यथा दृष्टिः पादमिता चतुर्थदशमे गुप्तारिभावा स्मृता अन्योन्यं सप्तमभे तथैकभवने प्रत्यक्षवैराखिला दृष्टं दृक्तृतीयं क्षुताह्वयमिदं कार्यस्य विध्वंसदं संग्रामादिविप्रदं दृश इमा स्युद्वादशांशान्तरे। ग्रहाणां वर्षकुण्डल्यां दृष्टि जन्माङ्गे यस्मिन् वर्णिताः। वर्षकुण्डल्यामस्यां चन्द्रः नवमे भावे मेषराशिस्थः। चन्द्रस्य प्रथमे पंचमे च भावे प्रत्यक्षस्नेहा दृष्टि पुनश्च तृतीये सप्तमे च भावे गुप्तस्नेहा दृष्टि वर्तते। शनिभौमो कुण्डल्यामस्यां तृतीय भावे तुलाराशिस्थो द्वयोः सप्तमे एकादशे च भावे प्रत्यक्षस्नेहा दृष्टि पंचमे प्रथमे च भावे गुप्तस्नेहा दृष्टि वर्तते। शुक्रः चतुर्थे भावे वृश्चिकराशिस्थः तस्मात् स्थानात् शुक्रः अष्टमं द्वादशं च भावं प्रत्यक्षस्नेह दृष्ट्या पश्यति। पुनश्च षष्ठं द्वितीयं च भावं गुप्तस्नेह दृष्ट्या पश्यति। सूर्यबुधगुरवश्च कुण्डल्यामस्यां धनुराशो पंचम भावस्थिताः सन्ति। तस्मात् स्थानात् सूर्यबुधगुरूणां नवमे भावे प्रथमे च भावे प्रत्यक्षस्नेहा दृष्टि पुनश्च सप्तमे भावे तृतीये च भावे गुप्तस्नेहा दृष्टि वर्तते। इदानीं वर्षकुण्डल्यामस्यां ग्रहाणां शत्रुदृष्टिः विचार्यते। वर्षकुण्डल्यामस्यां चन्द्राः मेषराशो नवमभावस्थितः तस्मात् स्थानात् चन्द्रः द्वादशं भावं षष्ठं भावं च गुप्तशत्रुदृष्ट्या नवमं भावं तृतीयं भावं च प्रत्यक्षशत्रुदृष्ट्या पश्यति। शनिभौमो तुलाराशो तृतीयभावस्थो तस्मात् स्थानात् शनिभौमो षष्ठं द्वादशं च भावं गुप्तशत्रुदृष्ट्या तथा च तृतीयं नवमं च भावं प्रत्यक्षशत्रुदृष्ट्या पश्यतः। शुक्रः वृश्चिकराशौ नवमभावस्थितः तस्मात् स्थानात् शुक्रः सप्तमं प्रथमं च भावं गुप्तशत्रुदृष्ट्या तथा च चतुर्थं दशमं च भावं प्रत्यक्षशत्रुदृष्ट्या पश्यति। सूर्यबुधगुरुवाः वर्षकुण्डल्यामस्यां धनुराशो पंचम भावस्थितः तस्मात् स्थानात् सूर्यबुधगुरुवाः अष्टमं द्वितीयं च स्थानं गुप्तशत्रुदृष्ट्या पंचमं एकादशं च स्थानं प्रत्यक्षशत्रुदृष्ट्या पश्यन्ति। वर्षकुण्डल्यां ग्रहाणां दृष्ट्यानुसारमेव
तेषां मित्रं ज्ञायते। येषां ग्रहाणां पारस्परिकी मित्रदृष्टि ते मिथा मित्राणि, येषां शत्रुदृष्टिः ते मिथा शत्रवः। यत्र दृष्टिसम्बन्धो न भवति ते मिथा समाः। वर्षकुण्डल्यां ग्रहाणां दृष्टि चक्रेण अनेनपि ज्ञायते। विषयसंग्रह। ग्रहाणां चतुर्विध संबंधेषु एकः दृष्टिसंबन्धोऽपि वर्तते। अनेनैव ग्रहदृष्टे महत्त्वं ज्ञायते। ग्रहाणां योगे सत्ये अपि यदि द्वयोः ग्रहयोः परस्परं संबन्धो न भवेत् तदा योगे सत्ये अपि ग्रहाणां शुभाशुभफलं न प्राप्यते। अतः ग्रहाणां सम्यक् शुभाशुभफलबोधाय ग्रह दृष्टि ज्ञातव्या। पाठ्यांशे अस्मिन् मया ग्रहाणां जातकशास्त्रानुसारिणी ताजिकशास्त्रानुसारिणी च ग्रहाणां दृष्टि प्रतिपादिता। ग्रहाणां सामान्य दृष्टि, ग्रहाणां विशिष्टा दृष्टि। ताजिकशास्त्रे ग्रहाणां स्नेहादृष्टि, ग्रहाणां शत्रुदृष्टि, जैमिनी मतानुसारं राशिदृष्टि च पाठ्यांशे अस्मिन् सोदाहरणं सचक्रं मया निरूपिता। धन्यवादाः।